ఓం यो हितां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च आयुक्कीर्तिं प्रजां ब्रह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरतीं यावतीर्वै देवतास्ता सर्वा वेदविधिब्राह्मणे वसन्तीं अन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवतीं सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयतीं शतं दीपस्य शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानं भवति शतायुः पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सहस्रं
पशून् पशून् सहस्रगो सहस्रं पशूनाप्नोत्याप्नोति पशून् सहस्रगो सहस्रं पशूनाप्नोति पशूनाप्नोत्याप्नोति पशून् पशूनाप्नोत्याप्नोति पशून्